नमो नमः। पत्राचारद्वारा संस्कृतम् इति पाठ्यक्रमस्य परिचयः इति द्वितीयसोपानस्य नवमे पाठे भवतां सर्वेषां स्वागतम्। अद्य वयं तव्यत् अनीयर् इति प्रत्ययोः द्वयोः विषये पठामः। पूर्वम् अस्माभिः अष्टमे पाठे विध्यर्थे कर्मणि लोट् लकारः कथं प्रयुज्यते इति पठितम्। तस्मिन्नेव अर्थे प्रयुज्यमानयोः तव्यत् अनीयर् इति प्रत्ययद्वयोः विषये अधुना पठामः। तो आज हम तव्यत् और अनीयर् इन दोनों प्रत्ययों के विषय में पढ़ेंगे। पिछले अभ्यास में हम विध्यर्थ में कर्मणि लोट का प्रयोग देख चुके हैं। उसी अर्थ में अभी हम तव्यत् और अनीयर् प्रत्यय का प्रयोग भी देखेंगे। आइए अभी हम कुछ वाक्यों को देखते हैं। पहले कर्मणि लोट के लकार के वाक्यों को देखते हैं और उसके साथ में तव्यत् अनीयर् वाक्यों को भी देखते हैं। पहला वाक्य है त्वया गृहं गम्यताम्। त्वया गृहं गम्यताम्, इसका अर्थ है हिंदी में तुम्हारे द्वारा घर जाया जाए, अर्थात तुम्हें घर जाना चाहिए। अस्यैव तव्यत् अनीयर् प्रत्यय अन्तेन यदि प्रयोगं कुर्मः तर्हि वाक्यम् एवं भवति। आदौ वयं तव्यदन्तं प्रयुज्य वाक्यं पश्यामः। त्वया गृहं गन्तव्यम्। त्वया गृहं गम्यताम् इति वाक्यस्य यः अर्थः अस्ति स एव अर्थः त्वया गृहं गन्तव्यम् इत्यनेनापि भवति। अर्थात् यस्मिन् अर्थे एतद् वाक्यं प्रयुज्यते तस्मिन्नेव अर्थे एतदपि प्रयोक्तुं शक्यते। अर्थात जिस अर्थ में जाना चाहिए, इस लोट अर्थ में कर्मणि लकार में हम इसको प्रयोग करते हैं, उसी अर्थ में ठीक हम तव्यदन्त वाक्य को भी प्रयोग कर सकते हैं। अधुना पश्यन्तु, अनीयर् इति पदस्य उपयोगं कृत्वा वाक्यम् अस्मिन्नेव अर्थे लिखामः। पश्यन्तु, वाक्यमस्ति त्वया गृहं गम्यताम्। अस्मिन् अर्थे अनीयरन्तस्य उपयोगः एवं करणीयः। कथं? पश्यन्तु, त्वया गृहं गमनीयम्। यः अर्थः त्वया गृहं गम्यताम् इति वाक्यस्य वर्तते, स एव अर्थः त्वया गृहं गमनीयम् इति वाक्यस्यापि भवति। अर्थात तुम्हारे द्वारा घर जाया जाए, इस अर्थ में जिस वाक्य को हम प्रयोग करते हैं त्वया गृहं गम्यताम्, ऐसे उसी अर्थ में हम इस वाक्य को भी प्रयोग कर सकते हैं, त्वया गृहं गमनीयम् इति। अत्र पश्यन्तु, पूर्वं वाक्यमस्ति त्वया गृहं गन्तव्यम् इति, द्वितीयं वाक्यमस्ति त्वया गृहं गमनीयम् इति। एतद् वाक्यद्वयमपि कस्मिन् अर्थे प्रयुज्यते? विध्यर्थे। विध्यर्थे यथा लोट् लकारस्य प्रयोगः अस्माभिः क्रियते तथैव विध्यर्थे तव्यत् अनीयर् इति प्रत्ययद्वयोः अपि उपयोगः क्रियते। अत्र पश्यन्तु, गन्तव्यम्, अत्र गं तव्यत्, गन्तव्यं गं तव्यत्। गमनीयम्, अत्र वर्तते गम् इति धातुः, अनीयर् इति प्रत्ययः। अभी हम दूसरे वाक्यों को देखेंगे। तो सीतया ग्रंथः पठ्यताम्, इसको हम दूसरी प्रकार से लिखेंगे तो ऐसा होता है, सीतया ग्रंथः पठितव्यः। इस वाक्य का अर्थ है सीता को ग्रंथ पढ़ना चाहिए।
जो अर्थ सीतया ग्रंथः पठ्यताम इस वाक्य का है, वही अर्थ सीतया ग्रंथः पठितव्यः इस वाक्य का भी है। इसको हम और दूसरी प्रकार से लिखेंगे तो सीतया ग्रंथः पठनीयः, इसका भी वही अर्थ है, सीता को ग्रंथ पढ़ना चाहिए। मतलब पठ्यताम का अर्थ जो है पढ़ना चाहिए, वही अर्थ है पठितव्यः और पठनीयः, इन दोनों का भी। अभी आप क्या समझे इससे? जो हम लोट लकार के अर्थ में, मतलब चाहिए चाहिए, इस अर्थ में हम जिस लोट लकार का प्रयोग करते हैं, उसी अर्थ में ठीक हम तव्यत और अनियर अंत इन दोनों का प्रयोग भी कर सकते हैं। तर्हि तृतीयं वाक्यं पश्यामः। भवद्भिः कार्यं क्रियताम। क्रियताम अर्थात करना चाहिए। एतदेव वाक्यं वयम् अन्यथा लिखामः। पश्यन्तु कथं लेखनीयं। भवद्भिः कार्यं कर्तव्यम् अर्थात क्रियताम इत्यस्य यः अर्थः वर्तते करना चाहिए इति, स एव अर्थः कर्तव्यम् इत्यस्यापि भवति। एतदेव वाक्यं वयं द्वितीयप्रकारेण लिखामः। पश्यन्तु भवद्भिः कार्यं करणीयम्। करणीयम् अर्थात करना चाहिए। अधुना किम् अवगतं भवद्भिः? भवद्भिः कार्यं क्रियताम् इति वाक्यं यस्मिन् अर्थे प्रयुज्यते तस्मिन्नेव अर्थे भवद्भिः कार्यं कर्तव्यम् इति वाक्यस्य अपि प्रयोगः कर्तुं शक्यः इति। तद्वदेव भवद्भिः कार्यं करणीयम् इति वाक्यस्यापि प्रयोगः कर्तुं शक्यते इति भवद्भिः एतावता अवगतं स्यात्। चतुर्थं वाक्यमस्ति अस्माभिः चित्राणि दृश्यन्ताम्। अस्य वाक्यस्य द्वितीयप्रकारेण लिखामः यदि, तर्हि वाक्यं भवति अस्माभिः चित्राणि द्रष्टव्यानि। दृश्यन्ताम् अस्य अर्थः देखना चाहिए। हमें चित्र देखना चाहिए। अस्यैव द्रष्टव्यानि अर्थात देखना चाहिए। अस्माभिः चित्राणि द्रष्टव्यानि, हमें चित्र देखना चाहिए। यः अर्थः लोट् लकारस्य वर्तते, स एव अर्थः तव्यत् प्रयुक्तवाक्यस्यापि भवति। एवमेव अनीयर् प्रयुक्तवाक्यस्यापि स एव अर्थः भवति। यथा अस्माभिः चित्राणि दर्शनीयानि अर्थात हमें चित्र देखना चाहिए। गंतव्यम गमनीयम अर्थात जाना चाहिए। पठितव्यः पठनीयः अर्थात पढ़ना चाहिए। कर्तव्यम करणीयम अर्थात करना चाहिए। द्रष्टव्यानि दर्शनीयानि अर्थात देखना चाहिए। अभी हम इसमें धातु और प्रत्यय को देखेंगे। गंतव्यम गम तव्यत, गमनीयम गम अनीयर, पठितव्यः पठ तव्यत, पठनीयः पठ अनीयर, कर्तव्यम कृ तव्यत, करणीयम कृ अनीयर, द्रष्टव्यानि दृश तव्यत, दर्शनीयानि दृश अनीयर। अधुना वयं पश्यामः। पढ़ना चाहिए, पठितव्यं पठनीयं, लिखना चाहिए, लेखितव्यं लेखनीयं, खाना चाहिए, खादितव्यं खादनीयं, करना चाहिए, कर्तव्यं
करणीयम, देखना चाहिए, द्रष्टव्यम, दर्शनीयम। अधुना वयं तव्यत् अनियर् प्रत्यय संबद्धानि कतिचन वाक्यानि पश्यामः। अभी हम तव्यत् अनियर् से जुड़े हुए वाक्यों को देखेंगे। मया पाठः पठनीयः, मया पाठः पठनीयः। मेरे द्वारा पाठ पढ़ा जाना चाहिए, मेरे द्वारा पाठ पढ़ा जाना चाहिए। त्वया सेवा करणीया, त्वया सेवा करणीया। तुम्हारे द्वारा सेवा की जानी चाहिए, तुम्हारे द्वारा सेवा की जानी चाहिए। तैः देवः पूजनीयः, उनके द्वारा देव पूजा जाना चाहिए। महिलया सस्यं पालनीयम, महिला के द्वारा पौधे का पालन किया जाना चाहिए। संपादकेन लेखकः मेलनीयः, संपादक के द्वारा लेखक से मिला जाना चाहिए। विक्रयिकेन ग्राहिका संतोषयितव्या, दुकानदार के द्वारा ग्राहिका संतुष्ट की जानी चाहिए। तया गोष्ठी गंतव्या, उसके द्वारा गोष्ठी जाया जाना चाहिए। छात्रेण फलं क्रेतव्यम, छात्र के द्वारा फल खरीदा जाना चाहिए। मित्रेण पिता द्रष्टव्यः, मित्र के द्वारा पिताजी को देखा जाना चाहिए। देवेन जनाः रक्षितव्याः, देव के द्वारा लोगों की रक्षा की जानी चाहिए। एतावता अस्माभिः तव्यत् अनियर् इति प्रत्ययोः अर्थः दृष्टः। अर्थात् चाहिए इत्यर्थे तव्यत् अनियर् इत्यनयोः प्रयोगः करणीयः इति अस्माभिः पठितम्। अभी हम देखते हैं इन दोनों का प्रयोग और किन किन अर्थों में कर सकते हैं। देखिए, आज्ञार्थ, आज्ञा का अर्थ है मतलब किसी और को आज्ञा देना। इस अर्थ में भी हम तव्यत् और अनियर् इन दोनों का प्रयोग कर सकते हैं। आज्ञार्थे वाक्यं पश्यामः। भवता कार्यं कर्तव्यम् अथवा भवता कार्यं करणीयम्, अर्थात तुम काम करो। अधुना अनयोः प्रत्ययोः द्वयोः वाक्ये कथं प्रयोगः करणीयः, अर्थात इन दोनों के प्रत्ययों के साथ हम वाक्य को कैसे लिखें, ये संशय हो सकता है। अब हम उस विषय के बारे में कुछ पढ़ेंगे। देखिए, कर्मणि प्रयोगः। तव्यत् अनियर् इति प्रत्ययद्वयोः प्रयोगः यथा कर्मणि प्रयोगः क्रियते तथैव अत्रापि क्रियते। मतलब हम जैसे कर्मणि प्रयोग करते हैं वैसे ही तव्यत् और अनियर् के साथ भी वाक्य का प्रयोग कर सकते हैं। जैसे कर्मणि प्रयोग में 3 अंश होते हैं, ये तो हम पहले पढ़ चुके हैं। अर्थात कर्मणि प्रयोगे कर्ता कर्म क्रियापदम् इति अंशत्रयं भवति इति पूर्वम् अस्माभिः पठितम्। कर्तृपदं तृतीया विभक्तौ, कर्मपदं प्रथमा विभक्तौ, क्रियापदं च कर्मपदानुगुणं भवति इति पूर्वम् अस्माभिः पठितमेव अस्ति। मतलब हम पहले पढ़ चुके हैं कर्मणि प्रयोग में कर्तृपद तृतीया विभक्ति में और कर्मपद प्रथमा विभक्ति में, क्रियापद कर्मपद के अनुगुण होता है। इस विषय में हम देख चुके हैं। जैसे अभी हम एक उदाहरण के द्वारा इसको समझेंगे। अधुना वयम् एकेन उदाहरणेन पश्यामः। त्वया ग्रन्थः पठितव्यः अथवा त्वया ग्रन्थः पठनीयः, अर्थात तुम्हारे द्वारा ग्रंथ पढ़ा जाए, अर्थात तुम ग्रंथ को पढ़ो। अथवा
तुम्हें ग्रंथ पढ़ना चाहिए। पश्यन्तु अत्र ग्रन्थः इति कर्मपदं, त्वया इति कर्तृपदं, पठितव्यः पठनीयः इति क्रियापदं वर्तते। त्वया इति कर्तृपदं तृतीया विभक्तौ, ग्रन्थः इति कर्मपदं प्रथमा विभक्तौ, पठितव्यः इति क्रियापदं कर्मपदानुगुणं च वर्तते। कर्मपदं ग्रन्थः इति उक्तं खलु। एतत् पदं कस्यां विभक्तौ वर्तते? ग्रन्थः इति प्रथमा विभक्तौ वर्तते। वचनमस्ति एकवचनम्, अतः एतदनुगुणं इससे जुड़ा पठितव्यः और पठनीयः ये दोनों भी ठीक प्रथमा विभक्ति और एक वचन में ही हमें प्रयोग करना चाहिए, क्योंकि ये कर्मणि प्रयोग में ही हम तव्यत् और अणीयर् इन दोनों प्रत्ययों की प्रयोग करते हैं। कर्मपदानुगुणं क्रियापदं भवति इति अस्माभिः पठितं। कर्मपदं प्रथमा विभक्तौ एकवचने अस्ति इति कारणेन क्रियापदमपि एकवचने प्रथमा विभक्तौ वर्तते। यदि कर्मपदं द्विवचने भवति, मतलब यदि कर्मपद द्विवचन में हो तो क्रियापद भी द्विवचन में ही होगा। जैसे अभी हम देखेंगे तो त्वया ग्रंथौ, ग्रंथौ कर्मपद द्विवचन में है, इसलिए पठितव्यौ, क्योंकि ये द्विवचन है इसलिए इसके अनुगुण ये भी द्विवचन में ही होना चाहिए। और पठनीयौ, पूरा वाक्य त्वया ग्रंथौ पठितव्यौ, त्वया ग्रंथौ पठनीयौ। यदि कर्मपदं बहुवचने वर्तते तर्हि क्रियापदमपि बहुवचने एव भवेत्। मतलब यदि कर्मपद बहुवचन में हो तो क्रियापद भी उसके अनुसार बहुवचन में ही होना चाहिए। जैसे हम अभी देखेंगे ग्रंथौ है ना, अभी द्विवचन में, इसको हम बदलेंगे बहुवचन में ग्रंथाः, तब क्रियापद भी बदलेगा बहुवचन में। कैसे? पठितव्याः, और ये भी पठनीयाः। तो अभी वाक्य बनेगा त्वया ग्रंथाः पठितव्याः, त्वया ग्रंथाः पठनीयाः। अधुना वयं द्वितीयं वाक्यं पश्यामः। त्वया लेखनी क्रेतव्या अथवा त्वया लेखनी क्रयणीया। अस्मिन् वाक्ये किं कर्मपदं वर्तते? लेखनी इति स्त्रीलिंग एकवचने प्रथमा विभक्तौ, अतः क्रेतव्या क्रयणीया इति पदद्वयमपि स्त्रीलिंगे प्रथमा विभक्तौ एकवचने प्रयुक्तौ स्तः। मतलब त्वया लेखनी क्रेतव्या अथवा त्वया लेखनी क्रयणीया, इन दोनों में लेखनी ये स्त्रीलिंग प्रथमा विभक्ति एक वचन में है, इसलिए इस कर्मपद के अनुगुण क्रेतव्या और क्रयणीया ये दोनों क्रियापद भी स्त्रीलिंग प्रथमा विभक्ति एक वचन में है। त्वया चित्रं द्रष्टव्यं, त्वया चित्रं दर्शनीयम्। अत्र कर्मपदमस्ति चित्रम् इति। नपुंसकलिंगे प्रथमा विभक्तौ एकवचने वर्तते एतत् कर्मपदम्। अतः क्रियापदं यत् वर्तते कर्तव्यम् इति एकस्मिन् वाक्ये, करणीयम् इति अन्यस्मिन् वाक्ये, तत् पदद्वयमपि तत् क्रियापदद्वयमपि नपुंसकलिंगे एकवचने प्रथमा विभक्तौ वर्तेते। मतलब चित्रम ये पद जो है ये नपुंसकलिंग प्रथमा विभक्ति एक वचन में है, इसलिए इस कर्म पद के अनुसार
कर्तव्यम ये क्रियापद भी नपुंसकलिंग एकवचन प्रथमा विभक्ति में है, वैसे करणीयम ये क्रियापद भी चित्रम इस कर्मपद के अनुसार नपुंसकलिङ्गयोः अपि प्रयोगः कर्मणि भवतः इति। अभी हम पुस्तक में दिए हुए अभ्यास को पढ़ेंगे और जानेंगे। पहला अभ्यास में पहला है तव्यत प्रत्ययान्त का रूप बनाने के लिए दिए हैं। तो हम अभी तव्यत प्रत्ययान्त रूप कैसे बनाएं देखते हैं। अधुना वयं तव्यत प्रत्ययान्त रूपाणि कथं सिद्ध्यन्ति इति पश्यामः। पश्यन्तु, पुस्तके उदाहरणार्थं गम धातोः तव्यत प्रत्ययान्तं रूपं दत्तं। गम तव्यत गन्तव्यं, गम इति धातुः, तस्मात् तव्यत इति प्रत्ययः गन्तव्यम् इति सिद्ध्यते। द्वितीयमस्ति ज्ञा, ज्ञा तव्यत ज्ञातव्यं। तृतीयं नृत् तव्यत नर्तितव्यम्। एवं पठ तव्यत पठितव्यं। भू तव्यत भवितव्यं। पश्यन्तु, अत्र गम तव्यत गन्तव्यं, ज्ञातव्यत ज्ञातव्यं। धातु ज्ञा, प्रत्ययः तव्यत, उभयोः मेलनेन ज्ञातव्यम् इति। परन्तु कुत्रचित् पठितव्यं भू भवितव्यम् इति इतव्यम् इतव्यम् इति दृश्यते। केषुचित् रूपेषु इतव्यमिति, केषुचित् रूपेषु केवलं तव्यत् इति च दृश्यते। एषः भेदः ज्ञातव्यः। एवम् अन्यानि उदाहरणानि सन्ति। चिन्त तव्यत् चिन्तितव्यं। धाव तव्यत् धावितव्यं। दृश तव्यत् द्रष्टव्यं। क्रीड तव्यत् क्रीडितव्यम्। अट तव्यत् अटितव्यं। दा तव्यत् दातव्यम्। एवं तव्यत् प्रत्ययान्तानां रूपाणि साधनीयानि भवन्ति। अधुना द्वितीयः वर्तते अनीयर् प्रत्ययान्तानाम् अभ्यासः। निम्नलिखित क्रियाओं के अनीयर प्रत्ययान्त रूप बनाइए। उदाहरण, ताड ताडनीयं। धातु अनीयर् योजनेन अनीयरन्तं रूपं भवति। पश्यन्तु, अत्र कथमस्ति। ताड इति धातुः, अनीयर् इति प्रत्ययः, रूपं ताडनीयम् इति। भेदः नास्ति एव। ताड अनीय, अत्र विद्यमानः रेपः गच्छति सर्वत्र, अतः रूपेषु रेपः न दृश्यते। ताड अनीयर् ताडनीयम्। एवं स्मृ अनीयर् स्मरणीयम्। अत्र ऋकारः अर् इति परिवर्तितः। अनन्तरं लिख अनीयर् लेखनीयम्। अत्र इकारस्य एकारः। रच अनीयर् रचनीयं। केवलं धातोः अनीय, धातु अनीय, धातु अनीय, एवमेव रूपेषु अपि दृश्यते। रच अनीयर् रचनीयं। हस अनीयर् हसनीयम् इति रूपाणि भवन्ति। हस अनन्तरं पश्यन्तु, वद वद अनीयर् वदनीयं। वस अनीयर् वसनीयं। पच अनीयर् पचनीयं। निन्द अनीयर् निन्दनीयं। त्यज अनीयर् त्यजनीयं। चल अनीयर् चलनीयम्। तृतीयः वर्तते, निम्नलिखित स्तंभों का परस्पर मिलान कीजिए। देखिए, यहाँ पे दो स्तंभ है, एक आ दूसरा आ। इसमें एक तरफ है पद और दूसरी तरफ है तव्यदन्त अनीयर्। एकस्मिन् पार्श्वे पदानि सन्ति, अन्यस्मिन् पार्श्वे तव्यदन्तानि अनीयरन्तानि च पदानि सन्ति। अधुना
अस्माभिः मेलनं करणीयम्। अनेन पदेन अत्र विद्यमानेषु पदेषु किं पदं युज्यते इति दृष्ट्वा मेलनं करणीयं। तत् कुर्मः। अस्मिन् पार्श्वे वर्तते वृक्षः, फलं, पुस्तकानि, विद्यालयः, वस्त्राणि, असत्यं, परोपकारः, गीतं, गन्धः, जलम् इति। द्वितीये भागे अस्ति क्षालनीयानि, गन्तव्यः, करणीयः, आघ्रातव्यः, आरोढव्यः, गातव्यम्, अनन्तरं पठनीयानि, पातव्यं, न वक्तव्यं, खादनीयम् इति। अधुना केन कस्य सम्बन्धः वर्तते इति पश्यामः। वृक्षः, वृक्षः क्षालनीयानि इति भवति वा? न। गन्तव्यः इति न भवति। करणीयः इति भवति वा? न खलु। तर्हि वृक्षः आघ्रातव्यः इति न भवति। कुतः? वृक्षः सूंघना है क्या? आघ्रातव्यः नाम सूंघना इति। सूंघना चाहिए, परन्तु वृक्षः आघ्रातव्यः इति न भवति। तर्हि वृक्षः आरोढव्यः। आरोढव्यः मतलब चढ़ना चाहिए। वृक्षः आरोढव्यः, वृक्ष को चढ़ना चाहिए, ये तो हो सकता है, इसलिए वृक्षः आरोढव्यः। द्वितीयं फलं। फलं क्षालनीयानि, गन्तव्यः, करणीयः, आघ्रातव्यः। येषु फलम् इति नपुंसकलिङ्गे एकवचने प्रथमाविभक्तौ अस्ति। अतः येषु पदेषु नपुंसकलिङ्गे प्रथमाविभक्तौ एकवचने विद्यमानानि पदानि कानि इति आदौ द्रष्टव्यानि। पश्यन्तु कानि तानि पदानि। गातव्यं, पातव्यं, न वक्तव्यं, खादनीयम्। एतानि पदानि नपुंसकलिङ्ग प्रथमाविभक्ति एकवचनपदानि सन्ति। कानि तानि पदानि? गातव्यं, पातव्यं, न वक्तव्यं, खादनीयम् इति। येषु पदेषु फलम् इत्यनेन कस्य सम्बन्धः भवितुम् अर्हति? पश्यन्तु, फलं गातव्यं, फल को गाना चाहिए, फल गाना चाहिए, हो सकता है क्या? नहीं हो सकता। फिर फलं पातव्यं, फल पीना चाहिए, पातव्यम पीना चाहिए, फल को नहीं पी सकते। न वक्तव्यम, नहीं बोलना चाहिए, तो फल के साथ न वक्तव्यम भी नहीं होगा। और खादनीयम, खाना चाहिए, फल को खाना चाहिए, फल खाना चाहिए, इसलिए फलम इसके साथ होगा खादनीयम। फलं खादनीयम। तृतीयमस्ति पुस्तकानि। पुस्तकानि इति नपुंसकलिङ्ग प्रथमाविभक्ति बहुवचने वर्तते। येषु पदेषु किं पदमस्ति नपुंसकलिङ्गे प्रथमाविभक्ति बहुवचने? पश्यन्तु, क्षालनीयानि, पठनीयानि इति पदद्वयमस्ति नपुंसकलिङ्गे प्रथमाविभक्तौ बहुवचने। पुस्तकानि क्षालनीयानि। क्षालनीयानि मतलब धोना चाहिए। पुस्तकों को नहीं धो सकते, इसलिए पुस्तकानि पठनीयानि। पठनीयानि पढ़ना चाहिए, तो पुस्तकानि पठनीयानि इति भवति। विद्यालयः। विद्यालयः इति प्रथमाविभक्तौ एकवचने अस्ति, पुंलिङ्गम्। अतः येषु पदेषु प्रथमाविभक्ति एकवचने पुंलिङ्गे विद्यमानं पदं किम्? गन्तव्यः, करणीयः, आघ्रातव्यः इति। येषु त्रिषु पदेषु विद्यालयः इति पदेन सम्बन्धः कस्य पदस्य भवति? पश्यन्तु, एतेषां पदानाम् अर्थानि आदौ ज्ञास्यामः।
गंतव्यः जाना चाहिए, करणीयः करना चाहिए और आघ्रातव्यः सूंघना चाहिए। फिर विद्यालय जाना चाहिए, विद्यालय को करना चाहिए, विद्यालय सूंघना चाहिए। कौन सा सही है? विद्यालयः गन्तव्यः इति उत्तरमस्ति। एवम् अनन्तरमस्ति वस्त्राणि। वस्त्राणि इति नपुंसकलिङ्गे प्रथमाविभक्तौ बहुवचने अस्ति। अतः येषु पदेषु नपुंसकलिङ्गे प्रथमाविभक्तौ बहुवचने विद्यमानं पदं किम् इति अस्माभिः अन्वेष्टव्यम्। नपुंसकलिङ्गे प्रथमाविभक्तौ बहुवचनं क्षालनीयानि, पठनीयानि इति पदद्वयमस्ति। पठनीयानि इति पदं पुस्तकानि इत्यनेन सह सम्बद्धमस्ति, अतः तद्विषये अधुना चर्चा एव नास्ति। अवशिष्टम् एकं पदं क्षालनीयानि इति। तो वस्त्राणि क्षालनीयानि, कपड़ों को धुलना चाहिए, इसलिए वस्त्राणि क्षालनीयानि इति सम्बन्धः भवति। असत्यम्, असत्यम् इति नपुंसकलिङ्ग प्रथमाविभक्ति एकवचने विद्यमानं पदम् अस्ति। अतः येषु पदेषु नपुंसकलिङ्गे प्रथमाविभक्तौ एकवचने किं पदं वर्तते इति अस्माभिः द्रष्टव्यम्। किं किमस्ति? पातव्यं, न वक्तव्यं, गातव्यम् इति त्रीणि पदानि अवशिष्टानि सन्ति। गातव्यम् अर्थः कः? गाना चाहिए। पातव्यं पीना चाहिए। न वक्तव्यम नहीं कहना चाहिए। तो असत्यम को गाना चाहिए, असत्यम पाना चाहिए, असत्यम नहीं कहना चाहिए। इन तीनों में उत्तर कौन सा सही हो सकता है? असत्यम न वक्तव्यम, क्योंकि असत्य नहीं कहना चाहिए। अतः असत्यम इत्यनेन न वक्तव्यम इत्यस्य सम्बन्धः भवति। अपरमस्ति परोपकारः। परोपकारः इति प्रथमाविभक्तौ एकवचने वर्तते, पुंलिङ्गं पदम्। तर्हि एतेषु पदेषु प्रथमाविभक्तौ एकवचने पुंलिङ्गे विद्यमानं पदं किम् इति अन्वेष्टव्यम्। करणीयः, आघ्रातव्यः इति पदद्वयमेव अवशिष्टं वर्तते। तर्हि अनयोर्मध्ये अनेन परोपकारः इति पदेन कस्य सम्बन्धः वर्तते? पश्यामः। अर्थज्ञानेन सह विषयः अपि स्पष्टो भवति। करणीयः करना चाहिए, परोपकारः करणीयः परोपकार करना चाहिए। आघ्रातव्यः सूंघना चाहिए, परोपकारः आघ्रातव्यः परोपकार सूंघना चाहिए। ये हो सकता है क्या? नहीं हो सकता। इसलिए परोपकारः करणीयः इति अस्य शब्दस्य अनेन सह सम्बन्धः। परोपकारः करणीयः। गीतम् अनन्तरमस्ति गीतम्। गीतम् इति नपुंसकलिङ्गे प्रथमाविभक्तौ एकवचने अस्ति। अतः येषु अवशिष्टेषु पदेषु इनमें जो बचा है, इनमें से हमें नपुंसकलिंग प्रथमाविभक्ति एकवचन पद को लेना चाहिए। कौन से बचे हैं? पातव्यम और गातव्यम। पातव्यम का अर्थ है, पातव्यम का अर्थ पीना चाहिए, गातव्यम का अर्थ है गाना चाहिए। तो गीतम को गाना चाहिए या गीतम गाना गाना चाहिए या गाना पीना चाहिए, दोनों में कौन सा सही है? गाना गाना चाहिए। इसलिए गीतम गातव्यम इति गीतम इत्यनेन गातव्यम इत्यस्य सम्बन्धः भवति। अनन्तरमस्ति गन्धः। गन्धः अर्थात्
खुशबू। गंधः इति प्रथमा विभक्तौ एकवचने पुंलिंगे अस्ति। इनमें जो बचा है इनमें से हमें देखना है कौन सा प्रथमा विभक्ति एकवचन पुल्लिंग में है। कौन सा बचा है? सिर्फ एक ही बचा है, आघ्रातव्यः। आघ्रातव्यः का अर्थ है सूंघना चाहिए, तो खुशबू को हमें सूंघना चाहिए, इसलिए गंधः आघ्रातव्यः। अस्य पदस्य अनेन सह सम्बन्धः। गंधः आघ्रातव्यः। अनन्तरमस्ति जलं। जलं पानी। एतदस्ति नपुंसकलिङ्गे प्रथमा विभक्तौ एकवचने। येषु पदेषु अवशिष्टमस्ति पातव्यं। पातव्यं मतलब पीना चाहिए, पानी को पीना चाहिए, पानी पीना चाहिए, इसलिए जलम के साथ होगा पातव्यम। जलं पातव्यम। पुनरेकवारम् एतेषां सम्बन्धम् अहं वाक्यं लिखित्वा दर्शयामि। पश्यन्तु। वृक्षः आरोढव्यः। वृक्षः आरोढव्यः। वृक्ष को छेड़ना चाहिए। फलं कुत्र अस्ति? खादनीयं। फलं खादनीयम्, अर्थात फल को खाना चाहिए। पुस्तकानि पठनीयानि। पुस्तकानि पठनीयानि। पुस्तकों को पढ़ना चाहिए। विद्यालयः गन्तव्यः। विद्यालय को जाना चाहिए। वस्त्राणि क्षालनीयानि। कपड़ों को धोना चाहिए। असत्यं न वक्तव्यम्। असत्य नहीं कहना चाहिए। परोपकारः करणीयः। परोपकार करना चाहिए। गीतं गातव्यं। गाना गाना चाहिए। गंधः आघ्रातव्यः। गंध को सूंघना चाहिए। जलं पातव्यं। पानी पीना चाहिए। अभ्यासे चतुर्थः अस्ति। नीचे प्रत्येक वाक्य का कर्तृपद, कर्मपद और धातु दी गई है। इनका उपयोग करते हुए तव्यत् अथवा अनियर प्रत्ययान्त पदों से कर्मणि प्रयोग में वाक्य बनाइए। उदाहरण दिया हुआ है भक्तः देवः नमस्कुरु। कर्तृपदमस्ति भक्तः, कर्मपदं देवः, धातुः नमस्कुरु इति। अत्र तव्यत् अनियर् प्रत्ययेषु वाक्यं कथं भवति इति पूर्वम् अस्माभिः पठितं। तत्र कर्तृपदं तृतीया विभक्तौ, कर्मपदं प्रथमा विभक्तौ, क्रियापदं यद् भवति तत् कर्मपदानुगुणं भवति इति पठितं। कर्ता जो होता है वो तृतीया विभक्ति में, कर्मपद जो होता है वो प्रथमा विभक्ति में, और क्रियापद जो होता है वो कर्मपद के अनुसार, मतलब कर्मपद यदि स्त्रीलिंग है तो क्रियापद स्त्रीलिंग में, कर्मपद पुल्लिंग है तो क्रियापद पुल्लिंग में, कर्मपद यदि एक वचन है तो क्रियापद एक वचन में, कर्मपद बहुवचन है तो क्रियापद बहुवचन में, ऐसा होता है। मतलब कर्मपद का जो लिंग, जो वचन होता है वही क्रियापद को भी होता है। ये बात हम पहले पढ़ चुके हैं। अभी उसको हम यहाँ पे कैसे करना देखेंगे उदाहरण पुरस्सर। देखिए, पहला वाक्य है भक्तः इति कर्तृपदं, देवः इति कर्मपदं, नमस्कृ इति धातुः। तर्हि अत्र कर्तृपदं विभक्तिः कः भवति कर्तृपदस्य? तृतीया विभक्तिः। भक्त इति अकारान्तं शब्दं पुंलिङ्गः वर्तते, अतः अस्य
तृतीया विभक्ति एकवचनं रूपं किं भवति? यथा रामशब्दस्य रामेण इति भवति तद्वदेव भक्तशब्दस्य तृतीया विभक्ति एकवचने भक्तेन इति भवति। कर्मपदं किं? देवः इति। देवः इति कीदृशः शब्दः? एषः प्रथमा विभक्ति एकवचने वर्तते, पुंलिङ्गः शब्दः, अकारान्तः शब्दः। तर्हि तदनुगुणं क्रियापदमपि प्रथमा विभक्तौ एकवचने पुल्लिङ्गे च भवति। क्रियापदं किं? नमस्कुरु इति। नमस्कुरु अस्मात् यदि तव्यत् प्रत्ययः योजयामः तर्हि पश्यन्तु, नमस्कुरु प्लस तव्यत् क्या होता है? नमस्कर्तव्यम। नमस्कर्तव्यम। यदि इसमें हम अनियर प्रत्यय लगाएंगे तो नमस्कुरु अनियर, तो रूप बनेगा नमस्करणीयम। कर्मपद कौन सा है? देवः। ये लिंग कौन सा है इस शब्द का? पुल्लिंग। तो जो तव्यत प्रत्ययांत और अनियर प्रत्ययांत रूप बने हैं ये भी पुल्लिंग में होना चाहिए इनको भी, इसलिए ये नमस्कर्तव्यः, नमस्करणीयः। देवः इति शब्दः पुल्लिङ्गे अस्ति, एकवचने अस्ति, प्रथमा विभक्तौ च अस्ति। अतः तव्यत् प्रत्ययान्तः नमस्कर्तव्यः इति भवति, अनियर् प्रत्ययान्तः नमस्करणीयः इति भवति। तर्हि वाक्यं किं भवति? पश्यन्तु पुस्तके, भक्तेन देवः नमस्करणीयः अथवा भक्तेन देवः नमस्कर्तव्यः इत्यपि वक्तुं शक्यते। एवमेव अनन्तरमस्ति कर्तृपदं गीतकारः, कर्मपदं गीतं, क्रियापदं रच्। तर्हि कर्तृपदं किं? गीतकारः, अकारान्तः पुल्लिङ्गशब्दः, रामशब्दवद् रूपं। तर्हि गीतकारेण, कर्मपदं गीतं, नपुंसकलिङ्गं, प्रथमा विभक्ति एकवचनं। गीतकारेण गीतम् इति भवति। धातुः रच इति धातुः, तस्य तव्यत् प्रत्ययान्तं रूपं रचितव्यम्, अणीयर् प्रत्ययान्तं रूपं रचनीयम्। कर्मपदम् अनुगुणं क्रियापदं भवति इति उक्तं खलु। तर्हि कथं भवति? कर्मपदं नपुंसकलिङ्गे अस्ति, अतः क्रियापदमपि नपुंसकलिङ्गे भवति खलु। तर्हि रच धातोः तव्यत् प्रत्ययान्तं रचितव्यम् इति नपुंसकलिङ्गे, कर्मपदं प्रथमा विभक्तौ एकवचने अस्ति, अतः रचितव्यम् इत्यपि एकवचने भवति। तर्हि रूपं किं भवति? रचितव्यम् इति। वाक्यं कथं भवति? गीतकारेण गीतं रचितव्यम्। यदि अनियर् प्रत्ययं योजयामः तर्हि रचनीयं। वाक्यं गीतकारेण गीतं रचनीयम् इति वाक्यद्वयं भवति। अनन्तरम् अत्र पश्यन्तु, कर्मकरी इति कर्तृपदं, प्रकोष्ठः इति कर्मपदं, धातुः मार्ज इति धातुः। मार्ज धातोः तव्यत् प्रत्ययं योजयामः यदि, तर्हि किं भवति? मार्ष्टव्यम्। मार्ज धातोः अनियर् प्रत्ययं योजयामः तर्हि मार्जनीयम् इति। प्रकोष्ठः इति कर्मपदमस्ति, कर्मकरी इति कर्तृपदम्, अस्य तृतीया विभक्तिः भवति, तर्हि कर्मकर्या। प्रकोष्ठः इति कर्मपदं प्रथमा विभक्तौ एकवचने एव भवति, अनन्तरं पुल्लिङ्गे अस्ति,
अतः मार्ज धातोः अनियर् प्रत्ययं योजयित्वा लिखामः तर्हि मार्जनीयः। वाक्यं भवति कर्मकर्या प्रकोष्ठः मार्जनीयः। अनन्तरं सज्जनाः इति कर्तृपदं, दुष्टाः इति कर्मपदं, परिह्रु इति धातुः। सज्जनाः इत्यस्य तृतीया, सज्जन, सज्जनाः इति, सज्जनेन इति तृतीया एकवचनं, सज्जनेन, सज्जनाभ्यां, सज्जनैः। तर्हि तृतीया बहुवचनं किं? सज्जनैः। अत्र प्रथमा बहुवचनं दत्तं, अतः अस्माभिः तृतीया बहुवचने लेखनीयं। तर्हि सज्जनैः दुष्टाः, कर्मपदं दुष्टाः, धातुः वर्तते परिह्रु। अस्मात् यदि अणियर् प्रत्ययं योजयामः तर्हि परिहरणीय इति भवति। दुष्टाः इति कर्मपदं बहुवचने अस्ति, अतः परिहरणीयाः इति बहुवचने भवति। तर्हि वाक्यं भवति सज्जनैः दुष्टाः परिहरणीयाः इति वाक्यं भवति। अनन्तरमस्ति निर्धनाः इति कर्तृपदं, कष्टानि इति कर्मपदं, अनुभुज् इति क्रियापदं, धातुः वर्तते। निर्धनाः इति बहुवचने अस्ति, अतः तृतीया बहुवचनं किं भवति? निर्धनैः। कष्टानि इति बहुवचने अस्ति कर्मपदम्, अतः तदनुगुणं धातुः अपि बहुवचने भवति। कष्टानि इति नपुंसकलिङ्गम्, अतः नपुंसकलिङ्गं बहुवचनम्। अनुभुज इति अनयोः मेलनेन यदि अणियर् योजयामः तर्हि अनुभोजनीयानि, यदि तव्यत् योजयामः तर्हि अनुभोक्तव्यानि इति भवति। तर्हि वाक्यं किं भवति? निर्धनैः कष्टानि अनुभोक्तव्यानि इति वाक्यं भवति। अन्यानि वाक्यानि एवमेव भवन्ति। अभ्यासे पंचमः अस्ति, लिंग लकार के रूपों का प्रयोग करते हुए निम्नलिखित वाक्यों को कर्तृवाच्य में परिवर्तित कीजिए। अस्माभिः पूर्वं पठितं विध्यर्थे विधिलिङ्गलकारः, तस्मिन्नेव अर्थे यदि कर्मणि प्रयोक्तव्यं तर्हि तव्यत् अणियर् इति प्रत्ययद्वयं भवति इति। तर्हि यदि कर्तरि वाक्यप्रयोगः करणीयः तर्हि विधिलिङ्गलकारः, कर्मणि तस्मिन्नेव अर्थे वाक्यं प्रयोक्तव्यं तर्हि तव्यत् अणियर् उपयुज्य वाक्यस्य प्रयोगः कर्तुं शक्यते। अधुना अत्र एकस्मिन् पार्श्वे तव्यत् अणियरन्तानि पदानि उपयुज्य वाक्यानि दत्तानि सन्ति। तानि वाक्यानि कर्मणि सन्ति। तर्हि अस्माभिः अधुना कर्तरि परिवर्तनीयम्। एतानि वाक्यानि अस्माभिः कर्तरि परिवर्तनीयानि। कर्तरि किं भवति इति? कर्तरि विधिलिङ्गलकारः भवति इति अस्माभिः पूर्वं पठितम्। अतः अत्र यानि वाक्यानि सन्ति एतानि वाक्यानि विधिलिङ्गलकारक्रियापदम् उपयुज्य कर्तरि प्रयोगं कुर्मः। पूर्वं पठितं कर्मणि प्रयोगे कर्तृपदं तृतीया विभक्ति, कर्मपदं प्रथमा विभक्ति, अनन्तरं क्रियापदं कर्मपदानुगुणं भवति इति पठितं। पहले हम पढ़ चुके हैं कि कर्तृपद तृतीया विभक्ति में, कर्मपद प्रथमा विभक्ति में और क्रियापद जो है वो कर्मपद के अनुसार होगा। कर्तरि प्रयोग में कैसा होता है? कर्तरि प्रयोग में कर्तृपद प्रथमा विभक्ति में, कर्मपद द्वितीया विभक्ति में और जो क्रियापद है वो कर्तृपद के अनुसार होता है। मतलब यहाँ पे 3 1 और यहाँ पे 1 2, 3 1 1 2 ऐसा हम याद कर सकते हैं। मतलब कर्तृपद तृतीया में और ये प्रथमा में।
और ये प्रथमा में और ये द्वितीया में, ऐसा। तो इसमें जो कर्तृपद है इनको हमें इसकी प्रथमा विभक्ति क्या है वो लिखना चाहिए, और जो कर्मपद है इसको हम द्वितीया विभक्ति में बदल के लिखना चाहिए। और ये जो क्रियापद है इसको विधिलिंग लकार में परिवर्तन करना चाहिए। इससे हमें कर्मणि वाक्य को कर्तरी में बदल सकते हैं। एक वाक्य उदाहरण पुरस्सर देखेंगे। पहला वाक्य है भक्तेन देवः पूजनीयः। इसका अर्थ है भक्त ने भगवान की पूजा करनी चाहिए। तो इसको यदि हम कर्तरी वाक्य में बदलने जाएंगे तो क्या होता है, भक्तेना ये तृतीया विभक्ति प्रथमा विभक्ति में बदल जाएगी। तृतीया विभक्ति ये अकारांत है और पुल्लिंग है और एक वचन में है, इसलिए इसको यदि हम बदलना जाएंगे तो इसकी प्रथमा विभक्ति, जैसे राम शब्द की तृतीया एक वचन रामेना है और उसकी प्रथमा एक वचन रामः, वैसे ही भक्तेन का प्रथमा एक वचन भक्तः। फिर दूसरा कर्मपद आया। कर्मपद है देवः। यहाँ पे प्रथमा एक वचन में है और ये भी अकारांत है। यदि इसको हम कर्तरी प्रयोग में बदलना चाहें तो इसको द्वितीया विभक्ति में बदलना पड़ेगा। तो ये प्रथमा एक वचन अकारांत, अकारांत शब्द की द्वितीया विभक्ति एक वचन शब्द कैसा होता है, जैसे रामम रामौ रामान, वैसे ही देवः देवम देवौ देवान। तो यहाँ पे एक वचन है इसलिए यहाँ पे भी एक वचन, देवः बदलेगा देवम। तो यहाँ पूजनीय जो है ये अनीयर प्रत्ययांत है। इस अर्थ में हम यहाँ पे विधिलिंग लकार की उपयोग करेंगे। ये कर्मणि प्रयोग है इसलिए ये इसके अनुसार एक वचन में है, पुल्लिंग में है और प्रथमा विभक्ति में है। ये कर्तरी प्रयोग है। तो यहाँ क्रियापद कैसे होगा, ये कर्तृपद के अनुसार होगा। कर्तृपद कैसा है, कर्तृपद प्रथम पुरुष में है, एक वचन में है, इसलिए यहाँ पे भी प्रथम पुरुष एक वचन का क्रियापद जो है वो यहाँ पे आएगा। धातु है पूज, इसकी विधिलिंग लकार में प्रथम पुरुष एक वचन होगा पूजयेत। तो वाक्य बनेगा भक्तः देवं पूजयेत। कर्मणि प्रयोग भक्तेन देवः पूजनीयः। कर्तरि प्रयोग भक्तः देवं पूजयेत। वैसे द्वितीयम् अस्माभिः भारः वोढव्यः इति। अत्र अस्माभिः इति कर्तृपदं, भारः इति कर्मपदं, वोढव्यः इति क्रियाविशेषणं। तव्यदन्तम् अस्ति। अस्माभिः इति बहुवचने अस्ति तृतीया विभक्तौ, भारः इति प्रथमा विभक्ति एकवचने पुल्लिङ्गे च अस्ति। यदि एतद् वाक्यम् अस्माभिः कर्तरि प्रयोक्तव्यं तर्हि किं करणीयम्, अस्माभिः इति पदस्य प्रथमा विभक्ति अर्थात् अस्मत् शब्दस्य प्रथमा विभक्ति बहुवचनं किं भवति, वयं। भारः इति प्रथमा विभक्ति एकवचनं पुंलिङ्गे अस्ति, अतः एतस्य कर्मपदस्य अत्र प्रथमा विभक्तौ वर्तते, अत्र द्वितीया विभक्तिः प्रयोक्तव्यः। द्वितीया विभक्ति भारम् इति। वोढव्य इति पदस्य विधिलिङ् लकारे परिणामः करणीयः। तर्हि अस्य विधिलिङ् लकारे प्रयोगः क्रियते। अनन्तरं क्रियापदम् एतद् यदस्ति तत् कर्तृपदानुगुणं भवति। वयम् इति उत्तमपुरुषे अस्ति, बहुवचने अस्ति, अतः तदनुगुणं क्रियापदमपि विधिलिङ् लकारस्य उत्तमपुरुषस्य बहुवचनं भवति, तत् वहेम इति। अतः अस्माभिः भारः वोढव्यः इति कर्मणि प्रयुक्तवाक्यस्य कर्तरि प्रयोगः भवति वयं भारं वहेम इति।
अनन्तरमस्ति किशोरेण विद्यालयः प्रवेष्टव्यः। किशोरेण इति कर्तृपदम् एतत् एकवचने अस्ति तृतीयाविभक्तौ, अस्य प्रथमाविभक्ति एकवचने परिणामः। तर्हि किशोरः इति। विद्यालयः इति कर्मपदम् एतदत्र प्रथमाविभक्ति एकवचने अस्ति, अकारान्तमस्ति, अतः कर्तरिप्रयोगे तस्य द्वितीया विभक्तिः। अनन्तरम् अकारान्तः अस्ति इति कारणेन रामशब्दवत् रूपाणि। तर्हि विद्यालयः इत्यस्य द्वितीया एकवचनं भवति विद्यालयम् इति। प्रवेष्टव्यः इति तव्यत् प्रत्ययान्तं प्रा इति उपसर्गः, विष् इति धातुः, तव्यत् इति प्रत्ययः। तर्हि अस्य विधिलिङ्गलकारस्य रूपं भवति अत्र। क्रियापदं कर्तृपदानुगुणं, कर्तृपदमस्ति प्रथमपुरुषे एकवचने, अतः अस्य प्रथमपुरुष एकवचनरूपं प्रविशेत् इति। तर्हि अस्य सम्पूर्णकर्मणि प्रयुक्तवाक्यस्य कर्तरिप्रयोगः एवं भवति। किशोरेण विद्यालयः प्रवेष्टव्यः इति कर्मणि किशोरः विद्यालयं प्रविशेत् इति कर्तरि। अनन्तरम् अन्तिममस्ति नायकेन विदेशः द्रष्टव्यः। नायकेन इति कर्तृपदं, विदेशः इति कर्मपदं, द्रष्टव्यः इति तव्यत् प्रत्ययान्तं। नायकेन इति अकारान्तं, तृतीया विभक्ति एकवचनं। विदेशः इति अकारान्तं, पुल्लिङ्गम्, अनन्तरम् एकवचनं। द्रष्टव्यः इति तव्यत् प्रत्ययान्तं, दृश् इति धातुः, तव्यत् इति प्रत्ययः। अस्य वाक्यस्य कर्तरिप्रयोगः कथं भवति? कर्तृपदस्य प्रथमाविभक्तौ परिणामः, कर्मपदस्य द्वितीयाविभक्तौ परिणामः, अनन्तरं द्रष्टव्यः इति तव्यदन्तस्य विधिलिङ्गलकारे परिणामः भवति। तर्हि एतद् अकारान्तं पुल्लिङ्गम् इति अस्माभिः पूर्वम् उक्तं। तर्हि एतस्य प्रथमा एकवचनं भवति नायकः। कर्मपदं वर्तते विदेशः इति, एतदपि अकारान्तं पुंलिङ्गम् एकवचनं। तर्हि एतस्य रामशब्दवदेव रूपाणि। तर्हि अस्यापि द्वितीया विभक्ति एकवचनं विदेशम् इति। अत्र कर्मपदानुगुणं तव्यदन्तम् अस्ति। कर्मपदं प्रथमा विभक्तौ एकवचने अस्ति इति कारणेन, पुंलिङ्गे अस्ति इति कारणेन द्रष्टव्यः इति तव्यदन्तमपि प्रथमा विभक्तौ एकवचने पुंलिङ्गे च प्रयुक्तं। परन्तु यदा अस्माभिः कर्तरिप्रयोगः क्रियते तदा क्रियापदं कर्तृपदानुगुणं भवति। कर्तृपदमस्ति नायकः इति, एषः प्रथमपुरुषशब्दः, अतः अत्र प्रथमपुरुषे क्रियापदं भवति। नायकः इति एकवचने, अतः एतदपि एकवचने। तर्हि दृशधातोः विधिलिङ्गलकारस्य प्रथमपुरुष एकवचनं क्रियापदं यदस्ति तदत्र भवति। किं? पश्येत् इति। अतः कर्मणि प्रयुक्तस्य नायकेन विदेशः द्रष्टव्यः इति अस्य वाक्यस्य कर्तरिप्रयोगः भवति नायकः विदेशं पश्येत् इति। अन्यानि यानि वाक्यानि सन्ति पुस्तके तानि एवमेव भवद्भिः करणीयानि भवन्ति। षष्ठः भागः। कोष्ठक में निर्दिष्ट कर्तरी अथवा कर्मणि के अनुसार दिए गए कर्तृ, कर्मा और धातु का प्रयोग करते हुए लिंगलकार, तव्यत् अथवा अनीयर प्रत्ययान्त रूप के साथ वाक्य बनाइए। प्रथममस्ति मानवः इति कर्तृपदं, धर्मः इति कर्मपदं, पाल इति धातुः। कर्तरिप्रयोगः करणीयः। उदाहरणं पश्यामः कथं भवेदिति। कर्तरिप्रयोगे कथं भवति? कर्तृपदं प्रथमाविभक्तौ, कर्मपदं द्वितीयाविभक्तौ, अनन्तरं क्रियापदं कर्तृपदानुगुणं भवति। कर्तृपदं यदि प्रथमपुरुषे भवति तर्हि क्रियापदं प्रथमपुरुषे, यदि एकवचने तर्हि क्रियापदम् एकवचने।
मध्यमपुरुषे तर्हि क्रियापदं मध्यमपुरुषे, एकवचने तर्हि एकवचने, बहुवचने तर्हि बहुवचने, एवं क्रियापदं भवति। एतदस्माभिः पूर्वं पठितमेव। अधुना पश्यन्तु, मानवः इति कर्तृपदमस्ति, तर्हि कर्तरिप्रयोगकरणसन्दर्भे एतत् प्रथमाविभक्तौ एकवचने भवति। अतः मानवः इति कर्तरि अपि मानवः। धर्मः इति कर्मपदं। कर्तरिवाक्ये कर्मपदं सर्वदा द्वितीयाविभक्तौ भवति इति सामान्यनियमः। अतः धर्मः इति अकारान्तपुंलिङ्गशब्दस्य द्वितीयाविभक्ति एकवचनं रामशब्दवत् भवति। रामम् इतिवत् धर्मः इत्यस्य धर्मम् इति भवति। तर्हि मानवः धर्मम् इति सिद्धं। धातुः वर्तते पाल इति। अस्य कर्तरिप्रयोगः। कर्तरिप्रयोगे विध्यर्थे कः लकारः भवति? लिङ्लकारः। अतः पालधातोः लिङ्लकारः कः? पालयेत्, पालयेतां, पालयेयुः इति। कर्तृपदमस्ति मानवः इति। तर्हि मानवः इति प्रथमपुरुष, वचनम् एकवचनम्। अतः पाल इति धातोः विधिलिङ्लकारस्य प्रथमपुरुष एकवचनस्य रूपं किं? पालयेत् इति। अतः क्रियापदं भवति पालयेत् इति। वाक्यं सम्पूर्णं कर्तरि मानवः धर्मं पालयेत् इति। यदि एतदेव वाक्यम् अस्माभिः कर्मणि प्रयोक्तव्यं तर्हि कथं भवति? मानवः इति पदं कर्तृपदं तृतीया मानवेन, धर्मम् इति कर्मपदं प्रथमाविभक्तौ धर्मः, पालयेत् इति क्रियापदम् अनियरन्तम् अथवा तव्यदन्तं, पालनीयम् अथवा पालितव्यं। कर्मपदं धर्म इति पुंलिङ्गे, अतः पालितव्यः, पालनीयः। तर्हि वाक्यं मानवेन धर्मः पालितव्यः, मानवेन धर्मः पालनीयः इति। अधुना अत्र कानिचन उदाहरणानि पश्यामः। कृषकः इति कर्तृपदं, सस्यम् इति कर्मपदं, पोष इति धातुः। कस्मिन् कर्तरिप्रयोगः कर्तव्यः? तर्हि कर्तरिप्रयोगे कर्तृपदं प्रथमाविभक्तौ, तर्हि एतदेवमेव भवति। कृषकः। कर्मपदं सस्यम्, एतदपि द्वितीयाविभक्तौ भवति। सस्यं नपुंसकलिङ्गम्, अतः सस्यम् इति। धातुः पोषधातुः, अस्य कर्तरिप्रयोगः किं भवति? पोषयेत्। कृषकः सस्यं पोषयेत् इति अस्य कर्तरिप्रयोगः। अपरम् उदाहरणं, कर्तृपदं सेविका, कर्मपदम् उपहारः, धातुः आ उपसर्गपूर्वक आङ्, नी धातुः। प्रयोगः कर्मणि करणीयः। कर्मणि कथं भवति? कर्तृपदस्य तृतीया विभक्तिः। सेविका इति आकारान्तः स्त्रीलिङ्गशब्दः, अस्य तृतीया विभक्ति एकवचनं। कथं? रमाशब्दवत्, रमया, रमाभ्यां, रमाभिः। एकवचनं सेविकया। सेविकया उपहारः। उपहारः इति कर्मपदमस्ति, अकारान्तः पुंलिङ्गशब्दः। कर्मणि प्रयोगे कर्मपदं प्रथमाविभक्तौ भवति, अतः उपहारः। अत्र कश्चन परिणामः एव नास्ति। उपहारः। आ उपसर्गपूर्वक नी धातोः कर्मणि प्रयोगे विद्यर्थे कथं भवति? तव्यदन्तम् अथवा अनियरन्तं प्रयोक्तव्यं। तर्हि आ नी यदि अस्मात् तव्यत् योजयामः तर्हि आनेतव्यं, यदि अनीयर् योजयामः तर्हि आनयनीयम् इति भवति। अत्र लिखामः आनेतव्यम्, आनेतव्य। कर्मपदमस्ति उपहारः इति। लिङ्गः पुंलिङ्गः,
अतः अस्यापि कर्मपदानुगुणं भवति खलु। लिङ्गं वचनं विभक्ति अनन्तरं सर्वं कर्मपदानुगुणं भवति अस्य तव्यत् प्रत्ययान्तस्य। अतः एतदपि पुल्लिङ्गे, एषः प्रथमाविभक्तौ एकवचने अस्ति, अतः एषोऽपि प्रथमाविभक्ति एकवचने भवति। तर्हि आनेतव्य इति शब्दस्य प्रथमाविभक्ति एकवचने पुंलिङ्गे आनेतव्यः इति भवति। अतः वाक्यं सेविकया उपहारः आनेतव्यः इति भवति। अपरमस्ति कर्तृपदं बालिका, कर्मपदं चित्रं, धातुः रच्, प्रयोगः कर्तरि करणीयः। कर्तरि प्रयोगे पूर्वम् उक्तमेव, प्रथमाविभक्तौ कर्तृपदं, द्वितीयाविभक्तौ कर्मपदम्, अनन्तरं क्रियापदं कर्तृपद अनुगुणं भवति। तर्हि बालिका शब्दस्य प्रथमाविभक्ति एकवचनं बालिका, चित्रम् इति कर्मपदस्य द्वितीयाविभक्ति एकवचनं चित्रम्, रच् धातोः कर्तरि, कर्तृपदमस्ति बालिका, एषः स्त्रीलिङ्गशब्दः, अधुना लिङ्गविवक्षा एव नास्ति कर्तरि। तर्हि अधुना अस्य किं, बालिका इति एकवचने अस्ति, प्रथमपुरुषे अस्ति, अतः रच धातोः लिङ्लकारस्य प्रथमपुरुष एकवचनरूपम् अत्र क्रियापदं भवति। रच धातोः किं भवति, प्रथमा एकवचने, प्रथमपुरुष एकवचने रचयेत्, अतः बालिका चित्रं रचयेत् इति अस्य कर्तरि प्रयोगः। अन्तिमं प्रकाशः इति कर्तृपदं, पत्रालयः इति कर्मपदं, धातुः गमधातुः, प्रयोगः कर्मणि करणीयः। कर्मणि प्रयोगे पूर्वमुक्तं तद्वदेव, कर्तृपदस्य तृतीयाविभक्तिः, कर्मपदस्य प्रथमाविभक्तिः, धातोः तव्यत् रूपम् अथवा अनीयर् रूपम्। प्रकाशः इत्यस्य एषः वर्तते अकारान्तशब्दः, पुल्लिङ्गशब्दः एकवचने, अतः अस्य रूपाणि रामशब्दवत् भवन्ति। तर्हि अस्य प्रथमाविभक्ति एकवचनस्य तृतीयाविभक्ति एकवचनं रूपं लेखनीयं। प्रकाशशब्दस्य तृतीयाविभक्ति एकवचनरूपं प्रकाशेन लिखामः, प्रकाशेन। पत्रालयः इति कर्मपदं, कर्मणि कर्मपदं प्रथमाविभक्तौ भवति। पत्रालयः इति अकारान्तः पुंलिङ्गशब्दः, तर्हि तस्य प्रथमा एकवचनं पत्रालयः एव, पत्रालयः। धातुः वर्तते गमधातुः, अस्य कर्मणि प्रयोगः करणीयः यदि, तर्हि तव्यत् अथवा अनीयर्। यदि तव्यदन्तः तर्हि गन्तव्यं, गन्तव्या, यदि अनीयरन्तः तर्हि गमनीय। गमधातोः तव्यत् गन्तव्य, गमधातोः अनीयर् गमनीय। एतद् अधुना अत्र प्रयोक्तव्यम्। अनयोः मध्ये यः कश्चन शब्दः प्रयोक्तुम् अर्हः, परन्तु तदा द्रष्टव्यम् अस्माभिः किं, कर्मणि प्रयोगे कर्मपदं कस्मिन् लिङ्गे अस्ति, कस्मिन् वचने अस्ति, कस्याञ्च विभक्तौ वर्तते इति। पत्रालयः इति पुंलिङ्गे वर्तते, अतः गन्तव्यशब्दः पुंलिङ्गे भवति। पत्रालयशब्दः एकवचने अस्ति, अतः गन्तव्यशब्दोऽपि एकवचने भवति। तर्हि यदि अत्र उपयोगं कुर्मः तस्य, तर्हि गन्तव्यः इति भवति। प्रकाशेण पत्रालयः गन्तव्यः। यदि अनीयरन्तस्य उपयोगं कुर्मः तर्हि गमनीयः।
प्रकाशेण पत्रालयः गमनीयः इति अस्य कर्मणि प्रयोगः भवति। एवमेव पुस्तकेषु विद्यमानानि अन्यानि अपि उदाहरणानि पश्यामः। नवममस्ति नागराजः इति कर्तृपदं, कर्मपदं संस्कृतं, धातुः पठधातुः, प्रयोगः कर्तरि करणीयः। नागराजः कर्तरिप्रयोगे कर्तृपदं प्रथमाविभक्तौ, कर्मपदं द्वितीयाविभक्तौ, क्रियापदं कर्तृपदानुगुणं। तर्हि नागराजशब्दस्य प्रथमाविभक्तिः नागराजः इति, संस्कृतम् इत्यस्य नपुंसकलिङ्गद्वितीयाविभक्ति एकवचनं संस्कृतम् इति, नागराजः संस्कृतं, धातुः पठ। नागराजः इति प्रथमपुरुषे वर्तते इति कारणेन पठधातोः प्रथमपुरुषरूपं किम् इति द्रष्टव्यं। कस्य लकारस्य? विधिलिङ्गलकारस्य। कुतः? अर्थः विध्यर्थः। अतः विध्यर्थे विधिलिङ्गलकारस्य प्रथमपुरुषस्य रूपाणि द्रष्टव्यानि। पठेत्, पठेतां, पठेयुः। नागराजः इति एकवचने अस्ति, अतः पठधातोः अपि प्रथमपुरुष एकवचन क्रियापदम् अत्र प्रयोक्तव्यं। तर्हि किं भवति? पठेत् इति। नागराजः संस्कृतं पठेत् इति अस्य कर्तरिप्रयोगः भवति। एवमेव अनन्तरमस्ति शशिकला पाठः पठ। शशिकला इति कर्तृपदं, पाठः इति कर्मपदं, पठ इति धातुः। कस्मिन् कर्मणि प्रयोगः कर्तव्यः? तर्हि कर्मणि प्रयोगे जानन्ति एव, कर्तृपदं तृतीया, कर्मपदं प्रथमा, क्रियापदम् अर्थात् तव्यदन्तम् अथवा अनियरन्तं यत्किञ्चित् तस्य कर्मपदानुगुणं लिङ्गवचनविभक्तयः भवन्ति इति। तर्हि अधुना पश्यामः अस्य कथमिति। शशिकला इति आकारान्तः स्त्रीलिङ्गशब्दः, अस्य रूपाणि रमाशब्दवत् भवन्ति। तर्हि शशिकलाशब्दस्य तृतीया एकवचनं शशिकलया। पाठः इति अकारान्तः पुंलिङ्गशब्दः, प्रथमाविभक्तौ अस्य प्रयोगः भवति कर्मणि वाक्ये, अतः पाठः इति कर्मणि वाक्ये अपि पाठः, प्रथमाविभक्ति एकवचनं पाठशब्दस्य पाठः। पठधातोः तव्यदन्तं पठितव्या, अनियरन्तं पठनीया। कर्मपदानुगुणं तव्यदन्तम् अनियरन्तं च भवतः, अतः कर्मपदं पुंलिङ्गे अस्ति, अतः पठितव्यशब्दः अपि पुंलिङ्गे। कर्मपदम् एकवचने अस्ति, अतः पठितव्यशब्दः अपि एकवचने भवति। तर्हि पठितव्यशब्दस्य प्रथमाविभक्ति एकवचनरूपं किं? पठितव्यः। तर्हि अधुना वाक्यं सम्पूर्णं कर्मणि शशिकलया पाठः पठितव्यः इति भवति। अन्यानि वाक्यानि अपि एवमेव साधनीयानि।